स्वस्ति वाचन। स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षरो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृषदस्वा मरुतः प्रश्निमातरः शुभं यावानो विदते को जगमयः अग्निजीवामनवः सूरचक्षुषो विश्वे नो देव हवसागमन्निः भद्रं कर्णेभिः शृणुयाम देव भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वागुंसस्तनो वीर्यसेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा यत्र न शक्रा जरसंतनो नाम पुतरासो यत्र पितरो भवन्ति मानो मध्यारीरिकतायुर्गन्तुः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्योः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरुषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः विश्वानि देव सवितदुर्रितानि परासुव यद्भद्रं तन्न आसुव गृहाणं त्वा गणपतिगं हवामहे प्रियाणं त्वा प्रियपतिगं हवामहे निधीनां त्वा निधिपतिगं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा अम्बे अम्बिके अम्बालिके न मानयति कश्चन सशस्त्र स्वकः सुभाद्रिकां काम्पीलवासिनीं सुशान्तिर्भवन्तु सुशान्तिर्भवतु। ओम श्रीमन्महागणाधिपतये नमः। ओम लक्ष्मीनारायणाभ्यां नमः। ओम लक्ष्मीनारायणाभ्यां नमः। ओम उमामहेश्वराभ्यां नमः। ओम वाणीगर्भाभ्यां नमः। ओम शशिपुरन्दराभ्यां नमः। ओम मातृभीतिचरणकमलोभ्यो नमः। ओम इष्टदेवताभ्यो नमः। ओम कुलदेवताभ्यो नमः। ओम ग्रामदेवताभ्यो नमः। इति श्री स्वस्ति वाचन।